अथ अष्टात्रिंशः सर्गः। ततस्य कपिशार्दूलस्तेन वाक्येन हर्षितः। सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। युक्तरूपं त्वया देवि भाषितं शुभदर्शने। सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च। स्त्रीत्वान्न त्वं समर्थासि सागरं यदि वर्तितुम्। मामधिष्ठाय विस्तीर्णं शतयोजनमायतं। द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते। रामादन्यश्च नार्हामि संस्पर्शमिति जानकी। एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः। काह्यन्या त्वामृते देवि ब्रूयाद्वचनमीदृशं। श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः। चेष्टितं यत्त्वया देवि भाषितं च ममाग्रतः। कारणैर्बहुभिर्देवि रामप्रियचिकीर्षया। स्नेहप्रस्कन्नमनसा मजैतत्समुदीरितं। लङ्काया दुष्प्रदेशत्वाद्दुस्तरत्वान्महोदधेः। सामर्थ्यादात्मनश्चैव मजैतत्समुदीरितम्। इच्छामि त्वां समानेतुमद्यैव रघुबन्धुना। गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतं। यदि नोत्सहसे यातुं मया सार्धमनिन्दिते। अभिज्ञानं प्रयच्छत्वं जानीयाद्राघवो हि यत्। एवमुक्ता हनुमता सीता सुरसुतोपमा। उवाच वदनं मन्दं बाष्पप्रग्रथिताक्षरम्। इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियम्। शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा। तापसाश्रमवासिन्याः प्राज्यमूलफलोदके। तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्या ह्यदूरतः। तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु। विहृत्य सलिलक्लिन्ना तवाङ्के समुपाविशम्। ततो मांससमायुक्तो वाजसः पर्यतुण्डयत्। तमहं लोष्टमुद्यम्य वारयामि स्म वायसं। धारयन् स च मां कायस्तत्रैव परिलीयते। न चाप्युपारमन्मांसाद्भक्षार्थी बलिभोजनः। उत्कर्षन्त्यां च रशनां क्रुद्धायां मयि पक्षिणे। स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहं। त्वयापहसिता चाहं क्रुद्धा संलज्जिता तथा। भक्षगर्धेन काकेन दारिता त्वामुपागता। आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशं। क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता। बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति। लक्षिताहं त्वया नाथ वायसेन प्रकोपिता। परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरम्। पर्याजेन प्रसुप्तश्च ममाङ्के भरताग्रजः। स तत्र पुनरेवाथ वायसः समुपागमत्। ततः सुप्तप्रबुद्धां मां राघवाङ्कात् समुत्थितां। वाजसः सहसागम्य विररादस्तनान्तरे। पुनः पुनरथोत्पत्य विददारसमाम्भृशं। ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः। वाजसेन ततस्तेन बलवत्कृष्यमानया। समयाबोधितः श्रीमान् सुखसुप्तः परं तपः। स मां दृष्ट्वा महाबाहुर्वितुन्नां स्तनयोस्तदा। आशीविषयिव क्रुद्धश्वसन् वाक्यमभाषत। केन तेनागनासोरुभिक्षतं वै स्तनान्तरं। कः क्रीडति स रोषेण पञ्चवक्त्रेण भोगिना। वीक्षमाणस्ततस्तं वै वाजसं समुदैक्षत। नखैः सरुधिरैस्तीक्ष्णैः मामेवाभिमुखं स्थितं। पुत्रः किल स चक्रस्य वाजसः पततां वरः। धरान्तरगतः शीघ्रं पवनस्य गतौ समः। ततस्तस्मिन्महाबाहुः कोपसंवर्तिते क्षणः। वाजसे कृतवान् क्रूरां मतिं मतिमतां वरः। सदर्भं संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत्। सदीप्त इव कालाग्निर्जज्वालाभिमुखो द्विजं। सतं प्रदीप्तं चिक्षेपदर्भं तं वाजसं प्रति। ततस्तं वाजसं दर्भः सोम्बरेनुजगामतं।
अनुसृप्तस्तदा काको जगाम विविधां गतिं त्राणकामयिमं लोकं सर्वं वै विचचारः सपित्रा च परित्यक्तः सुरैः सर्वैर्महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतं बधार्हमपि काकुत्स्थः कृपया पर्यपालयत् न शर्म लब्ध्वा लोकेषु तमेव शरणं गतः परिद्यूनं विषण्णं च सतमायां तमब्रवीत् मोघं कर्तुं न शक्यं तु ब्राह्ममस्त्रं तदुच्यतां हिनस्तु दक्षिणाक्षित्वच्छर इत्यथ सोऽब्रवीत् ततस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं दत्त्वा सदक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयं मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरे त्वत्तः क्षमसे तं महीपते सकुरुष्व महोत्साहः कृपां मजिनरर्षभ त्वया नाथवतीनाथ ह्यनाथायिव दृश्यते आनृशंस्यम्बरो धर्मस्त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारपारभक्षोभ्यं गाम्भीर्यात्सागरोपमं भर्तारं स समुद्राय धरण्यावासवोपमम् एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न नागानापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ताः प्रतिसमेघितुं तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परं तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वायिवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परं तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अथाब्रवीन्महातेज हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवती दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षि नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवति तस्मिंश्च सीतासुरसुतोपमा उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम् कौसल्यालोकभर्तारं सुषुभेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्राजितो रामं सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् ह्रियमाणां तदा वीरो न तु मां वेदलक्ष्मणः वृद्धोपसेवी लक्ष्मीवाञ्छक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वसुरस्य मे मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तोऽधुरि यस्यां तु तामुद्भगति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत्
स ममार्थाय कुशलं भक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रावस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्य निर्योगे प्रमाणं हरिसत्तम राघवस्त्वत्समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाश्च मे नाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिवकौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवाजेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्याजोजावासनह्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीता दर्शनजेन सह हृदयेन गतो रामं शरीरेण तु निष्ठितः मणिवरमुपगृह्यतं महार्घं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे वायसवृत्तान्तकथनं नाम अष्टात्रिंशत् सर्गः ॐ